अयि भो मित्राणि, संस्कृतशिक्षकाः, संस्कृतछात्राः, संस्कृतानुरागिणः च, अस्माभिः कश्चन विषयः गम्भीरतया स्वीकरणीयः। सः नाम संस्कृतपाठनं, संस्कृतभाषाशिक्षणं केन प्रकारेण भवेत् इति। चिन्त्यतां, प्राचीनकाले यदा मुद्रणादिकं न भवति स्म तदा तु श्रुतिपरम्परा एव आसीत्। श्रुतिपरम्परा नाम ध्वनिमाध्यमं। श्रुत्वा एव सर्वः विषयः ग्रहीतव्यः आसीत्। श्रुत्वा श्लोकः ग्रहीतव्यः, एवं श्रवणेन पुनः पुनः उच्चारणेन, श्रुत्वा उक्त्वा च सर्वस्यापि शास्त्रस्य अभ्यासः भवति स्म। पुस्तकावलम्बनम् इदानीं प्रिंटिंग टेक्नोलॉजी आगमन अनन्तरं किल एतावत् जातम्। अतः अस्माभिः पुनरपि इदानीं तस्य ध्वनिमाध्यमस्य एव उपयोगः अधिकतया करणीयः। संस्कृतभाषाशिक्षणाय ध्वनिमाध्यमः अधिकप्रभावी भवति, यतः भाषाशिक्षणं खलु एतत्। तस्मात् अस्माभिः भाषायाः ध्वनिमाध्यमेन एव पाठः करणीयः। न केवलं भाषायाः, शास्त्राणामपि गम्भीरविषयाणाम् अपि ध्वनिमाध्यमेन खलु पाठनम् अधिकं करणीयम्। ग्रन्थस्य लिखितस्य उपयोगम् अकृत्वा एव यदि ध्वनिमाध्यमेन पाठयति तदा छात्राणामपि तत्र अधिकम् अवधानं करणीयं भवति। अवधानं विना छात्रः ग्रहीतुं पुनः स्मर्तुमपि न शक्नोति। न केवलं विषयबोधनाय अपि तु अभ्यासानां कृते अपि ध्वनिमाध्यमस्य बहुविध प्रयोगान् कर्तुं शक्नुमः। अद्य अहम् एतावदेव निवेदयामि। अग्रे एतद्विषये वयम् इतोप्यधिकं चिन्तयिष्यामः।